ओम श्री परमात्मने नमः। श्रीमद्भगवद गीता अथ द्वितीयो अध्याय। ओम नमो भगवते वासुदेवाय। ओम। संजय उवाच। तं तथा कृपयाविष्टं श्रुपूर्णाकुलेक्षणं विसीदन्तमिदं वाक्यमुवाच मधुसूदनः। श्रीभगवानुवाच। कुतस्त्वाकश्मलमिदं विषमेशमुपस्थितम् अनार्यजुष्टं स्वर्गं कीर्तिकरमर्जुन। क्लैब्यं मास्मगमः पार्थ न तत्त्वयुयुपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्तप। अर्जुन उवाच। कथम भीष्ममहं संख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हा वरिसूदन। गुरुन् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यं पीह लोके हत्वार्थकामांस्तु गुरुनिहैव भुञ्जीये भोगान् रुधिरप्रदिग्धान्। न चैत द्विधः कतर्नो गरीयो यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा नो जिजीविषां स्तेव स्थिताः प्रमुखे धार्तराष्ट्राः। कार्पण्यदोषोपहत स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः। यच्छ्रेयः स्यानिश्चिन्तं ब्रवीतन्मे शिष्यस्तेऽहं साधिमां त्वां प्रपन्नं। न हि प्रपश्यामि ममापनुद्यादमुच्छौषणमिन्द्रियाणाम् अवाप्य भूमाव स्वपत्नमृतं राज्यं शूराणामपि चाधिपत्यम्। संजय उवाच। एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तप न योत्स्य इति गोविन्दमुक्त्वा तुष्णीं बभूव। तमुवाच हृषीकेशः प्रहस्यनीव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच। असोच्यानन्वसोचस्त्वं प्रज्ञावादांश्च भाषसे गतासून् नानुशोचन्ति पंडिताः। न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परं। देहिनोऽस्मिन्नथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति। मात्रा स्पर्शातु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्यांस्तास्तिति छस्व भारत। यम ही न व्यथयन्ते ते पुरुषं पुरुषर्षभ सम दुखम सुखम धीरम सो मृत्युआय कल्पते। ना सतो विद्यते भावो ना भावो विद्यते सतः उभयोरपि दिष्टोन्तस्तवन योत्स तत्त्वदर्शिभिः। अविनाशी तु तद्विद्धि येन सर्वमिदं ततं विनाशं व्यवसायश्च न कश्चित् कर्तुमर्हति। अन्तवन्त इमे देहा नित्यसयोकिता शरीरिणः अनाशिनो प्रमेयस्य तस्मादुद्धस्व भारत। यो एनं व्यक्ति हंतारम यश्चैनं मन्यते हतम उभौ तो न विजानितो नायम हन्ति नो हन्यते नो जायते म्रियते वा कदाचिन्नायं भूत्वा भाविता वा न भूयः। अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। वेदा विनाशिनं नित्यं यो एनं जो वयं कथं स्वपुरुषः पार्थ कं घातयति हन्तिकं। वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णन्यानि संयाति नवानि देहि। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः नो चैनं क्लिद्यन्त्यापो न शोष्यति मारुतः। अच्छेद्योऽयं दाह्योऽयं क्लिद्यशोष्य एव च नित्यः सर्वगतः स्थाणुर्चलोऽयं सनातनः। अव्यक्त्योऽयं चिन्त्योऽयं विकार्यो यमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि। अथ चैनम नित्य जातम नित्यम वा मन्यसे मृतम तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। जातस्य हि ध्रुवो मृत्यु ध्रुवं जन्म मृतस्य च तस्माद् परिहार्येऽर्थे न त्वं शोचितुमर्हसि। अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिवेदना। आश्चर्यवत् पश्यति कश्चिदेन माश्चर्यवद्वदति तथैव चान्यः आश्चर्यवच्चेन मन्यः शृणोति श्रुत्वापयनं वेदना चैव कश्चित्। देहि नित्यं वध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि। स्वधर्मपि चावेक्ष न विकम्पितुमर्हसि। धर्म्याद्धियुद्धाच्छ्रेयोन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारं पावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम्। अथ चेतमिमं धर्म्यं संग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापं वापस्यसि। अकीर्तिं चापि भूतानि कथिष्यन्ति ते वयं संभावितस्य चाकीर्तिर्मरणादति विच्यते। भयादरणादुपर्तं मनसन्ते त्वां महारथा येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम्। अवाच्य वादांश बहुन वदिष्यन्ति तवाहिता निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किं। हतो वा प्रापस्यसि स्वर्गं जित्वा वा भोक्ष्यसे महिं तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः।
सुख दुखे समे कृत्वा लाभा लाभौ जया जयो ततो युद्धाय युज्वस्व नैवं पापं वापस्यसि एषा ते भीहिता सांख्ये बुद्धिर्योगे त्विमां शृणु बुद्धया युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रम नाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमवस्य धर्मस्य त्रायते महतो भयात् व्यवसायितमिका बुद्धिरेके कुरुनन्दन बहुशाखा हनन्ताश बुद्धयो व्यवसायिनां यामिमां पुष्पितां वाचं प्रवदन्त विपश्चितः वेदवादर्ता पार्थ नान्यदस्तिति वादिनः कामात्मानः स्वर्गपरा जन्म कर्म फल प्रदाम क्रिया विशेष बहुलाम भोगैश्वर्य गतिम प्रति भोगैश्वर्य प्रसक्तानां त्वयापहृत चेतसां व्यवसायितमिका बुद्धि समाधौ न विधीयते त्रैगुण्य विषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वंद्वो नित्य सत्वस्थो निर्योग क्षेम आत्मवान यावानर्थ उदपाने सर्वतः संप्लुतोदके तावान सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफल हेतुर्भुर्मा ते संगोस्तु कर्मणि योगस्थः कुरु कर्माणि संगम त्यक्त्वा धनंजय सिद्धय सिद्धयो समो भूत्वा समत्वं योग उच्यते दूरेन ह्यवरम कर्म बुद्धि योगात् धनंजय बुद्धो शरण मनविच्छ कृपणा फल हेतवः बुद्धि युक्तो जहाति उभय सुकृत दुष्कृते तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम कर्मजं बुद्धि युक्ता ही फलं त्यक्त्वा मनीषिणः जन्म बंध विनिर्मुक्ता पदम गच्छन्त नाम्यम् यदा ते मोह कलीलं बुद्धिर्व्यतितरिष्यति तदा गतांसि निर्वेदं श्रोतिव्यस्य श्रुतस्य च श्रुति विप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिस्तदा योगं वापस्यसि अर्जुन उवाच स्थित प्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थित धिः किं प्रभासेत किमासीत व्रजेत किम श्री भगवान उवाच प्रजहाति यदा कामान सर्वान् पार्थ मनोगतान् आत्मन्येवात्मना तुष्टः स्थित प्रज्ञस्त दोच्यते दुखेष्वनुद्विग्मनाः सुखेषु विगतिस्पृहः वीतराग भय क्रोधः स्थित धीरु मुनिरुच्यते यह सर्वत्रान भी स्नेहस्त प्राप्य शुभाशुभम नाभिनंदति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहर्ते चायम कुर्मोंगा नीव सर्वशः इंद्रियानिंद्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विषया विनिर्वर्तन्ते निराहारस्य देहिनः रसो वर्जम रसोप्यस्य परम दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इंद्रियाणि प्रमाथीनि हरन्ति प्रशभं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वसे हि यसेन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः संगेस्तु सुपजायते संगात संजायते कामः कामात् क्रोधो भिजायते क्रोधाद् भवति सम्मोहः सम्मोहात् स्मृति विभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति राग द्वेष वियुक्तेस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेर्यात्मा प्रसादं दिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्यासु बुद्धिर्परिवर्तिष्ठते नास्ति बुद्धिर्युक्तस्य नाचायुक्तस्य भावना न चाभावयतः शान्तिर्शान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनोनु विधीयते तदस्य हरति प्रज्ञां वायुर्नावमिवाम्भसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणिन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः आपूर्यमानं चल प्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामा यं प्रविशन्ति सर्वेषु शान्तिमाप्नोति न काम कामी विहाय कामन्यः सर्वान् पुमांश्चरित निःस्पृहः निर्ममो निरहङ्कारः स्वशान्तिं धिगच्छति एषा ब्राह्मी स्थितिः पार्थ नयनां प्राप्य विमुह्यति स्थित्वा सामन्तकालेऽपि ब्रह्म निर्माण मृच्छति ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे सांख्ययोगो नाम द्वितीयोऽध्यायः।